अस्माभिः शूद्रकस्य गुणवैभव पराक्रम विषये विचारः कृतः आसीत्। अधुना वयं पुनः शूद्रकस्य गुणवैभव पराक्रम विषयस्य अवशिष्टांशे चर्चां कुर्मः। यस्मिंश्च राजनि जित जगत् परिपालयति महीं चित्रकर्मसु वर्णशंकराः रतेषु केशग्रहाः काव्येषु दृढबन्धाः शास्त्रेषु चिन्ता स्वप्नेषु विप्रलम्भः छत्रेषु कनकदण्डाः ध्वजेषु प्रकम्पाः गीतेषु रागविलसितानि करिषु मदविकाराः चापेषु गुणच्छेदाः गवाक्षेषु जालमार्गाः शशिकृपाणकवचेषु कलङ्काः रतिकलहेषु दूतसम्प्रेषणानि सार्यक्षेषु शून्यगृहा न प्रजानाम् आसन्। यस्य च परलोकात् भयम् अन्तःपुरिकालकेषु भङ्गः नूपुरेषु मुखरता विवाहेषु करपीडनम् अनवरतमखाग्नि धूमेन अश्रुपातः तुरगेषु कशाभिघातः मकरध्वजे चापध्वनिरभूत् तस्य च राज्ञः कलिकाल भवपुञ्जीभूत कृतयुगानुकारिणी त्रिभुवन प्रसव भूमिरिव विस्तीर्णा मज्जन मालव विलासिनी कुचतटा स्फालन जर्जरित उर्मिमालया जलावगाहन अवतारित जय कुंजर कुंभ सिंदूर संधायमान सलिलया उन्मद कलहंस कुल कोलाहल मुखरित कूलया वेत्रवत्या परिगता विदिशाभिधाना नगरी राजधान्यासीत् सतस्यांच विजिता शेष भुवन मंडलतया विगत राज्य चिंता भार निवृत्तः द्वीपांतर्गतानेक भूमिपाल मौलिमाला ललित चरण युगलः वलयमिव लीलया भुजेन भुवन भारम उद्वहन अमर गुरुमपि प्रज्ञयोपहसद्भिर अनेक कुल क्रमागतैर असकृत आलोचित नीति शास्त्र निर्मल मनोभिरलुब्धैः स्निग्धैः प्रबुद्धैश्चामात्यैः परिवृतः समान वयोविद्यालंकारैर अनेक मूर्धाभिषिक्त पार्थिव कुलोद्गतैर अखिल कला कलापालोचन कठोर मतिभिर अप्रगल्भैः कालविद्भिः प्रेमानुरक्त हृदयैर ग्राम्य परिहास कुशलैर इंगिताकार वेदिभिः काव्य नाटकाख्यान आख्यायिका लेख्य व्याख्यानदि क्रिया निपुणैर अति कठिन पीवर स्कंधोरु बाहुभिर असकृत वदलित समद रिपुगज घटा पीठ बंधैः केशर किशोर कैरिव विक्रमैक रसैरपि विनय व्यवहारिभिर आत्मनः प्रतिबिंबैरिव राजपुत्रैः सह रममाणः प्रथमे वयसि सुखम अतिचिरम उवास। अयं गद्यांशः संस्कृत गद्य साहित्यस्य अमरकवेः बाणभट्टस्य अमरकृति कादम्बरी कथायाः पूर्वभागात् उद्धृतः। अधुना वयं गद्यांशेऽस्मिन् प्रयुक्तपदानां वाक्यानां च संस्कृतभाषया भावपूर्णां व्याख्यां कुर्मः। पुनः जित जगति अर्थात निर्जित लोके यस्मिंश्च राजनि अर्थात यस्मिन् नृपतौ शूद्रके महीम अर्थात पृथिवीं परिपालयति शासति सति केवलं चित्रकर्मसु अर्थात केवलम आलेख्य कर्मसु वर्णसंकराः रक्तपीतादि परस्पर संबंधाः न तो प्रजासु अर्थात अन्य जातेः अन्य जात्युत्पादित रूपा वर्णसंकराः आसीत् रतेषु अर्थात रतिकर्मसु रमणेषु वा केशग्रहा भवति स्म सौकर्य संपादनाय केशग्रहणं भवति स्म
न तु प्रजाकलहेषु तद्राज्ये कलहाभावात्। काव्येषु कविकर्मसु दृढबन्धाः गाढरचना भवति स्म, न तु कारागारादिषु अपराधाभावात्। अर्थात शूद्रकस्य राज्ये कारागारे न कश्चिदपि निबद्धः आसीत्। शास्त्रेषु ऋषिशासनग्रन्थेषु चिन्ता ध्यानं भवति स्म, न तु अन्नादिषु लोकस्य सस्यादि संपन्नत्वात्। स्वप्नेषु शयनदशासु विप्रलम्भाः भवन्ति स्म, प्रतारणाः भवन्ति स्म, न तु अन्य समयेषु। छत्रेषु अर्थात आतपत्रेषु कनकदण्डाः भवन्ति स्म, सुवर्णयस्त्रयः भवन्ति स्म, न तु प्रजासु सुवर्णस्य दण्डदानं। स्वधर्मानुसारेण प्रजानां व्यवहारात् कस्यचिदपि दण्ड्यत्व अभावात्। केवलं ध्वजेषु पताकासु प्रकम्पाः चाञ्चल्यानि भवन्ति स्म, न तु लोकचित्तेषु भयाभावात्। ध्वजविषये विश्वकोशे लिखितं वर्तते, ध्वजं चिह्नं पताकायां ध्वजः सौण्डिकशेफसोः खड्वाङ्गेषु च इति विश्वः। गीतेषु गानेषु रागविलसितानि वसन्तादि रागव्यवहाराः भवन्ति स्म, न तु लोकेषु मात्सर्य आचरणानि भवन्ति स्म। अर्थात सर्वेषामेव सच्चरित्राणि भवन्ति स्म। करिषु गजेषु मदविकारः दानवारिविकृतयः भवन्ति स्म, न तु लोकेषु अहंकार विचेष्टितानि भवन्ति स्म। चापेषु धनुषु गुणच्छेदः मौर्वीकर्तनानि भवन्ति स्म, न तु लोकेषु बद्य विनयादि विलोपः। गवाक्षेषु वातायनेषु जालमार्गाः भवन्ति स्म, वायुप्रवेशः क्षुत्रपथाः भवन्ति स्म, न तु लोकेषु कपटव्यापारः। शशिकृपाणकवचेषु अर्थात चंद्रे खड्गे वर्मणि च कलंकाः अर्थात चिन्हानि भवन्ति स्म, न तु प्रजासु अपवादाः सच्चरित्रत्वात्। रतिकलहेषु रमणविवादेषु दूतसंप्रेषणानि भवन्ति स्म, संचारक प्रेषणानि भवन्ति स्म, न तु समरेषु तदभावात्। सार्यक्षेत्रेषु गुटिकाक्षेत्रेषु शून्यगृहाः गुटिकारहितस्थानानि भवन्ति स्म, न तु ग्रामनगरेषु निर्जनानि गृहाणि। प्रजानां लोकानाम् आसन् अभवन् राजदेय द्रव्यजन्यपीडाभावात्। पुनः यस्य शूद्रकस्य परलोकात् जन्मान्तरात् न तु शत्रुवर्गात् भयम् अर्थात भीतिः अंतःपुरिकालकेषु अंतःपुरिकानाम् अंतःपुरवासिनीनां कामिनीनाम् अलकेषु अलकेषु नाम चूर्णकुन्तलेषु भङ्गः भवति स्म। परलोकात् अत्र भीत्रार्थानां भयहेतुः इति सूत्रेण अपादान संज्ञा भवति। तेन सूत्रेणैव अत्र पंचमी विभक्तेः प्रयोगः। नूपुरेषु मंजीरेषु मुखरता शब्दायमानता न तु प्रजासु वाचालता। केवलं विवाहेषु परिणयेषु करपीडनं पाणिग्रहणं न तु राजदेय द्रव्यग्रहः। अनवरत मखाग्निधूमेन अर्थात निरंतर याग वहनि धूमेन अश्रुपातः नेत्राम्बुनिपातः भवति स्म, न तु शोकादिना असमय प्राण वियोगाद् अभावात्। तुर्गेषु अश्वेषु कशाभिघातः चर्मदंड प्रहारः भवति स्म, न तु चौरादिषु न तु चौरेषु राज्ये चौर्यादेर अभावात्। शूद्रकस्य राज्ये चौरादि कर्माणि नहीं भवन्ति स्म। मकरध्वजे अर्थात कामदेवे चापध्वनिः चापस्य धनुष ध्वनि टंकारः न तु सैन्यजने।
प्रायेण युद्धादेर अभावात् तस्य राज्ये युद्धादि कर्माणि प्रायशः नहि भवन्ति स्म। एवं पुनः तस्य राज्ञः नृपतेः शूद्रकस्य कलिकाल कलियुगः तस्मात् भयं भीतिः तेन पुञ्जीभूतम् अवयव संकोचेन एकत्रीभूतं यत् कृतयुगं तत् अनुकर्तुं शीलं यस्याः सा तादृशी त्रिभुवन प्रसव भूमिरिव जगत्त्रयोत्पत्ति स्थानमिव विस्तीर्णा विस्तृता मज्जन्मालव विलासिनी मज्जन्तीनां गाहमानानां मानव विलासिनीनां मालव देश वनितानां कुतटतानां पयोधर स्थलानां आस्फालनेन आघातेन जर्जरिताः चूर्णीकृताः ऊर्मीणां तरंगाणां माला पंक्तयः यस्याः सा तया जलावगाहन अवतारित अर्थात जलावगाहनाय नीरावलोडनाय अवतारिताः रक्षकैः प्रवेशिताः ये जयकुंजराः विजयगजाः तेषां कुंभेषु शिरः पिंडेषु यत् सिंदूरं नागजं तेन संध्यायमानम् आरक्तं सलिलं जलं यस्याः सा तया उन्मद कलहंस अर्थात उन्मदम प्रमत्तं यत् कलहंस कुलं कदम्ब समूहं तस्य कोलाहलेन ध्वनिना मुखरीकृतं शब्दायमानीभूतं कूलं तटं यस्याः सा तया वेत्रवत्या एतन्नामिकया नद्या परिगीता परिवृता विदिशाभिधाना विदिशा संज्ञका नगरी आसीत्। सः शूद्रकः तस्यां विदिशायां सुखम अतिचिरमुवास इति प्रायेण दूरेण अन्वयः करणीयः अस्माभिः। अत्र प्रथमान्तपदानि राजविशेषणानि ततः तृतीयान्तपदानि अमात्यानां तथा राजपुत्राणां च विशेषणानि विजिताशेष भुवन मंडलतया निर्जित निखिल लोक समूहतया विगत राज्य चिंता भार निवृत्तः दूरी भूत राज्य कर्म श्रमातिशय सुखोपेता द्वीपांतरागतानेक अर्थात विविध देश विशेषतया बहु महीपत शिरः श्रेणी सेवित पदयुगः वलयमिव कंकणमिव लीलया क्रीडया भुजेन बाहुना भुवन भारम लोकधुरम उद्वहन धारयन प्रज्ञया अर्थात बुद्धिया अमर गुरुम बृहस्पतिमपि उपहसद्भिः उपहासं कुर्वद्भिः तिरस्कुर्वद्भिरित्यर्थः अनेक कुल क्रमागतैः अनेकैः बहुभिः कुल क्रमागतैः वंश परंपरागतैः असकृत आलोचित नीति शास्त्र निर्मल मनोभिः अर्थात निरंतर ध्यात नयागम विमल मानसैः अलुब्धैः अलोलुपैः स्निग्धैः वात्सल्य युक्तैः प्रबुद्धैः अर्थात विद्वद्भिः अमात्यैः परिवृतः परिवेष्टितः समान वयोविद्यालंकारैः तुल्यावस्था शास्त्रज्ञान विभूषणैः अनेक मूर्धाभिषिक्त पार्थिव कुलोद्गतैः बहुकृताभिषेक नृपवंश प्रभवैः अखिल कला कलाप लोचन कठोरमतिभिः अविकल विज्ञान वृंद विमर्श दृढ़ बुद्धिभिः आदि प्रगल्भैः अर्थात प्रतिभाशालिभिः कालविद्भिः ये कालम जानन्ति तैः अवसर ज्ञातृभिः प्रेमानुरक्त हृदयैः प्रेमासक्त मानसैः अग्राम्य परिहास कुशलैः अग्राम्य अर्थात नागरिक नर्म वचो विलास चतुरैः इंगिताकार वेदिभिः चेष्टा कृत ज्ञातृभिः काव्य नाटकाख्यान नाम कविता प्रेक्षणक चूर्णक गद्य काव्य विशेष चित्रकर्म विवृत प्रभृत कृति दक्षैः अति कठिन पीवर नाम महादृढ़ पुष्ट बाहुमूल्य जानु प्रांत भुजैः असकृत वद दलित
नाम निरंतर मर्दित मत्त विपक्ष हस्ति समूह पृष्ठे स्थिता केशरी किशोर कैः सिंह शावकैरिव विक्रमैक रसैरपि पराक्रम मुख्या शक्तिभिरपि विनय व्यवहारिभिः प्रश्रय व्यवहरणैः आत्मनः स्वस्य प्रतिबिंबैरिव मूर्तिभिरिव राजपुत्रैः नृपसूनिभिः साकं रममाण विहरन् प्रथमे आद्ये वयसि आद्ये अवस्थायां तारुण्ये इत्यर्थः यदा सा तरुणः आसीत् शूद्रका इत्याशयः सुखं सुखपूर्वकं सुखेन वा अतिचिरं बहुकालं यावत् उवास वसति स्म। अस्तु, इदानीं यावत् अस्माभिः शूद्रकस्य गुण पराक्रम चरित्र कर्म अथ च विदिशा विधानायाः नगर्याः विषये विचारः कृतः आसीत्। इतः परं वयं पुनः अग्रे विचार विमर्शाय चर्चां कर्तुं पुनः मिलामः। धन्यवादः।